अथ व्यासमहर्षिप्रोक्तं श्रीरुद्रस्तोत्रम्। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगं ईशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्य योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिम् अमूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानम् आदित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगम् ईशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्य योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिम् अमूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानम् आदित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगम् ईशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्य योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिम् अमूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं। कालाग्निं कालदहनं कामदं कामनाशनं। नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानम् आदित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगम् ईशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्य योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिम् अमूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं। नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानम् आदित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगम् ईशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्य योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिम् अमूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं। नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानम् आदित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगम् ईशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्य योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिम् अमूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानम् आदित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। व्यास उवाच। नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगम् ईशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्य योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिम् अमूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानम् आदित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। श्रीकूर्मपुराणे पूर्वभागे त्रिंशाध्यायान्तर्गतं व्यासमहर्षिप्रोक्तं श्रीरुद्रस्तोत्रम्। अथ श्रीशिवनामवल्यष्टकम्। हे चन्द्रचूडमदनान्तकशूलपाणे स्थाणो गिरीश गिरिजेश महेश शम्भो भूतेश भीतभयसूदन मामनाथं संसारदुःखगहना जगदीश रक्ष। हे पार्वती हृदयवल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश चाप। हे वामदेव भवरुद्रपिनाकपाणे संसारदुःखगहना जगदीश रक्ष। हे नीलकण्ठ वृषभध्वज पञ्चवक्त्रा लोकेश शेषवलय प्रमथेश शर्वा। हे धूर्जटे पशुपते गिरिजापते मां संसारदुःखगहना जगदीश रक्ष। हे विश्वनाथ शिवशङ्कर देवदेवा गङ्गाधर प्रमथनायक नन्दिकेश बाणेश्वरान्धकरिपो हरलोकनाथ संसारदुःखगहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकालविभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाथ संसारदुःखगहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकण्ठगणाधिनाथ भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहना जगदीश रक्ष। कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयन त्रिजगन्निवास नारायण प्रियमदापह शक्तिनाथ संसारदुःखगहना जगदीश रक्ष। विश्वेश विश्वभवनाशक विश्वरूपा विश्वात्मक त्रिभुवनैकगुणाधिकेश। हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीश रक्ष। गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय। हे चन्द्रचूडमदनान्तकशूलपाणि स्थाणो गिरीश गिरिजेश महेश शम्भो भूतेश भीतभयसूदन मामनाथं संसारदुःखगहना जगदीश रक्ष। हे पार्वती हृदयवल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश चाप हे वामदेव भवरुद्रपिनाकपाणे संसारदुःखगहना जगदीश रक्ष। हे नीलकण्ठ वृषभध्वज पञ्चवक्त्रा लोकेश शेषवलय प्रमथेश शर्व हे धूर्जटे पशुपते गिरिजापते मां संसारदुःखगहना जगदीश रक्ष। हे विश्वनाथ शिवशङ्कर देवदेव गङ्गाधर प्रमथनायक नन्दिकेश बाणेश्वरान्धकरिपो हरलोकनाथ संसारदुःखगहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकालविभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाथ संसारदुःखगहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकण्ठगणाधिनाथ भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहना जगदीश रक्ष। कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयन त्रिजगन्निवास नारायण प्रियमदापह शक्तिनाथ संसारदुःखगहना जगदीश रक्ष। विश्वेश विश्वभवनाशक विश्वरूप विश्वात्मक त्रिभुवनैकगुणाधिकेश हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीश रक्ष। गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय। हे चन्द्रचूडमदनान्तकशूलपाणि स्थाणो गिरीश गिरिजेश महेश शम्भो भूतेश भीतभयसूदन मामनाथं संसारदुःखगहना जगदीश रक्ष। हे पार्वती हृदयवल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश चाप हे वामदेव भवरुद्रपिनाकपाणे संसारदुःखगहना जगदीश रक्ष। हे नीलकण्ठ वृषभध्वज पञ्चवक्त्रा लोकेश शेषवलय प्रमथेश शर्व हे धूर्जटे पशुपते गिरिजापते मां संसारदुःखगहना जगदीश रक्ष। हे विश्वनाथ शिवशङ्कर देवदेव गङ्गाधर प्रमथनायक नन्दिकेश बाणेश्वरान्धकरिपो हरलोकनाथ संसारदुःखगहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकालविभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाथ संसारदुःखगहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकण्ठगणाधिनाथ भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहना जगदीश रक्ष। कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयन त्रिजगन्निवास नारायण प्रियमदापह शक्तिनाथ संसारदुःखगहना जगदीश रक्ष। विश्वेश विश्वभवनाशक विश्वरूप विश्वात्मक त्रिभुवनैकगुणाधिकेश। हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीश रक्ष। गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय। हे चन्द्रचूडमदनान्तकशूलपाणे स्थाणो गिरीश गिरिजेश महेश शम्भो भूतेश भीतभयसूदन मामनाथं संसारदुःखगहना जगदीश रक्ष। हे पार्वती हृदयवल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश चाप। हे वामदेव भवरुद्रपिनाकपाणे संसारदुःखगहना जगदीश रक्ष। हे नीलकण्ठ वृषभध्वज पञ्चवक्त्रा लोकेश शेषवलय प्रमथेश शर्व। हे धूर्जटे पशुपते गिरिजापते मां संसारदुःखगहना जगदीश रक्ष। हे विश्वनाथ शिवशङ्कर देवदेव गङ्गाधर प्रमथनायक नन्दिकेश बाणेश्वरान्धकरिपो हरलोकनाथ संसारदुःखगहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकालविभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाथ संसारदुःखगहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकण्ठगणाधिनाथ भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहना जगदीश रक्ष। कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयना त्रिजगन्निवास नारायण प्रियमदापह शक्तिनाथ संसारदुःखगहना जगदीश रक्ष। विश्वेश विश्वभवनाशक विश्वरूप विश्वात्मक त्रिभुवनैकगुणाधिकेश। हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीश रक्ष। गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय। हे चन्द्रचूडमदनान्तकशूलपाणे स्थाणो गिरीश गिरिजेश महेश शम्भो भूतेश भीतभयसूदन मामनाथं संसारदुःखगहना जगदीश रक्ष। हे पार्वती हृदयवल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश चाप। हे वामदेव भवरुद्रपिनाकपाणे संसारदुःखगहना जगदीश रक्ष। हे नीलकण्ठ वृषभध्वज पञ्चवक्त्रा लोकेश शेषवलय प्रमथेश शर्व। हे धूर्जटे पशुपते गिरिजापते मां संसारदुःखगहना जगदीश रक्ष। हे विश्वनाथ शिवशङ्कर देवदेव गङ्गाधर प्रमथनायक नन्दिकेश बाणेश्वरान्धकरिपो हरलोकनाथ संसारदुःखगहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकालविभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाथ संसारदुःखगहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकण्ठगणाधिनाथ भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहना जगदीश रक्ष। कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयन त्रिजगन्निवास। नारायण प्रियमदापह शक्तिनाथ संसारदुःखगहना जगदीश रक्ष। विश्वेश विश्वभवनाशक विश्वरूप विश्वात्मक त्रिभुवनैकगुणाधिकेश। हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीश रक्ष। गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय। शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय। हे चन्द्रचूडमदनान्तकशूलपाणे स्थाणो गिरीश गिरिजेश महेश शम्भो। भूतेश भीतभयसूदन मामनाथं संसारदुःखगहना जगदीश रक्ष। हे पार्वती हृदयवल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश चाप। हे वामदेव भवरुद्रपिनाकपाणे संसारदुःखगहना जगदीश रक्ष। हे नीलकण्ठ वृषभध्वज पञ्चवक्त्र लोकेश शेषवलय प्रमथेश शर्व। हे धूर्जटे पशुपते गिरिजापते मां संसारदुःखगहना जगदीश रक्ष। हे विश्वनाथ शिवशङ्कर देवदेव गङ्गाधर प्रमथनायक नन्दिकेश। बाणेश्वरान्धकरिपो हरलोकनाथ संसारदुःखगहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकालविभो गणेश। सर्वज्ञ सर्वहृदयैकनिवासनाथ संसारदुःखगहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकण्ठगणाधिनाथ। भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहना जगदीश रक्ष। कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयन त्रिजगन्निवास। नारायण प्रियमदापह शक्तिनाथ संसारदुःखगहना जगदीश रक्ष। विश्वेश विश्वभवनाशक विश्वरूप विश्वात्मक त्रिभुवनैकगुणाधिकेश। हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीश रक्ष। गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय। शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय। हे चन्द्रचूडमदनान्तकशूलपाणे स्थाणो गिरीश गिरिजेश महेश शम्भो। भूतेश भीतभयसूदन मामनाथं संसारदुःखगहना जगदीश रक्ष। हे पार्वती हृदयवल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश चाप। हे वामदेव भवरुद्रपिनाकपाणे संसारदुःखगहना जगदीश रक्ष। हे नीलकण्ठ वृषभध्वज पञ्चवक्त्र लोकेश शेषवलय प्रमथेश शर्व। हे धूर्जटे पशुपते गिरिजापते मां संसारदुःखगहना जगदीश रक्ष। हे विश्वनाथ शिवशङ्कर देवदेव गङ्गाधर प्रमथनायक नन्दिकेश। बाणेश्वरान्धकरिपो हरलोकनाथ संसारदुःखगहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकालविभो गणेश। सर्वज्ञ सर्वहृदयैकनिवासनाथ संसारदुःखगहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकण्ठगणाधिनाथ। भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहना जगदीश रक्ष। कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयन त्रिजगन्निवास। नारायण प्रियमदापह शक्तिनाथ संसारदुःखगहना जगदीश रक्ष। विश्वेश विश्वभवनाशक विश्वरूप विश्वात्मक त्रिभुवनैकगुणाधिकेश। हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीश रक्ष। गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय। शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय। श्रीमत्परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत्पूज्यपाद शिष्यस्य श्रीमच्छंकर भगवतः कृतौ श्री शिवनामावल्यष्टकं श्री शिवार्पणमस्तु। मृत संजीवन स्तोत्रम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारासारतरं पुण्यं गुह्याद्गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनाभिधं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरोपी मामाग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतो। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतो। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतो। गदाभयकरः प्राणा नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शोलाभयकरः सर्व विद्यानम् अधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतो। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतो। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरो पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावये सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्रुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारासारतरं पुण्यं गुह्याद्गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनाभिधं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरोपी मामाग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतो। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतो। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतो। गदाभयकरः प्राणा नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शोलाभयकरः सर्व विद्यानम् अधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतो। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतो। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरो पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावये सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्रुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारासारतरं पुण्यं गुह्याद्गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनाभिधं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरोपी मामाग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतो। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यं सर्वदावतो। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतो। गदाभयकरः प्राणा नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्व विद्यानम् अधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतो। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतो। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरो पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावये सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्रुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारासारतरं पुण्यं गुह्याद्गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनाभिधं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरोपी मामाग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतो। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतो। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतो। गदाभयकरः प्राणा नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्वा विद्यानम् अधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतो। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरो पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावये सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्रुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारासारतरं पुण्यं गुह्याद्गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनाभिधं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरोपी मामाग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्यां सदावतो। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतो। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेवः पश्चिमे मां सदावतो। गदाभयकरः प्राणा नायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शोलाभयकरः सर्वा विद्यानम् अधिनायकः। ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतो। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरो पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावये सुसमाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्रुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देवा युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगाश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभं। श्रीवसिष्ठप्रणीतं मृतसञ्जीवनस्तोत्रं श्रीमहामृत्युञ्जयार्पणमस्तु।